श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 19 सर्गः। अनरण्य रावण युद्धं शापश्च। अथ जित्वा मरुत्तं सः प्रययौ राक्षसाधिपः नगराणि नरेन्द्राणां युद्धकाङ्क्षी दशाननः। समासाद्य तु राजेन्द्रान् महेन्द्रवरुणोपमान् अब्रवीद्राक्षसेन्द्रस्तु युद्धं मे दीयतामिति। निर्जिताः स्मेति वा ब्रूता येष मे हि सुनिश्चयः अन्यथा कुर्वतामेवं मोक्षो नैवोपपद्यते। ततस्त्वभीरवः प्राज्ञाः पार्थिवा धर्मनिश्चयाः मन्त्रयित्वा ततोऽन्योन्यं राजानः सुमहाबलाः। निर्जिताः स्मेत्यभाषन्त ज्ञात्वा वरबलं रिपोः दुष्यन्तः सुरथो गाधिः गयो राजा पुरूरवाः। ये ते सर्वे ब्रुवंस्तात निर्जिताः स्मेति पार्थिवाः अथायोध्यां समासाद्य रावणो राक्षसाधिपः सुगुप्ताम् अनरण्येन शक्रेणेवामरावतीम्। सतं पुरुषशार्दूलं पुरन्दरसमं बले प्राह राजानमासाद्य युद्धं देहीति रावणः। निर्जितोऽस्मीति वा ब्रूहि त्वमेवं मम शासनम्। अयोध्याधिपतिस्तस्य श्रुत्वा पापात्मनो वचः अनरण्यस्तु संक्रुद्धः राक्षसेन्द्रम् अथाब्रवीत्। दीयते द्वन्द्वयुद्धं ते राक्षसाधिपते मया सन्तिष्ठ क्षिप्रमायत्तः भव चैवं भवाम्यहम्। अथ पूर्वं श्रुतार्थेन निर्जितं सुमहद्बलं निष्क्रामत् तन्नरेन्द्रस्य बलं रक्षोवधोद्यतम्। नागानां 10,000 वाजिनां नियुतं तथा रथानां बहुसाहस्रं पत्तीनां च नरोत्तमा। महीं संच्छाद्य निष्क्रान्तं सपदातिरथं रणे ततः प्रवृत्तं सुमहत् युद्धं युद्धविशारदा अनरण्यस्य नृपतेः राक्षसेन्द्रस्य चाद्भुतम्। तद्रावणबलं प्राप्य बलं तस्य महीपतेः प्राणस्य तददा सर्वं हव्यं हुतमिवानले। युद्ध्वा च सुचिरं कालं कृत्वा विक्रममुत्तमं प्रज्वलन्तं समासाद्य क्षिप्रमेवावशेषितम्। प्राविशत् संकुलं तत्र शलभा इव पावकम्। नश्यति स्म बलं तत्र हव्यं हुतमिवानले सोपश्यत् तन्नरेन्द्रस्तु नश्यमानं महाबलम्। महार्णवं समासाद्य वनापगसितं यथा
ततः शक्रधनुः प्रख्यं धनुर्विस्फारयन् स्वयम् आससादनरेन्द्रस्तं रावणं क्रोधमूर्च्छितः। अनरण्येन ते मात्याः मारीचशुकसारणाः प्रहस्तसहिता भग्नाः व्यद्रवन्तमृगा इव। ततो बाणशतान्यष्टौ पातयामास मूर्धनि तस्य राक्षसराजस्य इक्ष्वाकुकुलनन्दनः। तस्य बाणाः पतन्तस्ते चक्रिरे न क्षतिं क्वचित् वारिधारा इवाभ्रेभ्यः पतन्तो गिरिमूर्धनि। ततो राक्षसराजेन क्रुद्धेन नृपतिस्तदा तलेनाभिहतो मूर्ध्नि सरथान्निपपातः। स राजा पतितो भूमौ विह्वलाङ्गः प्रवेपितः वज्रदग्ध इवारण्ये सालो निपतितो यथा। तं प्रहस्याब्रवीद्रक्षः इक्ष्वाकुं पृथिवीपतिं किमिदानीं फलं प्राप्तं त्वया मां प्रतियुध्यता। त्रैलोक्ये यो द्वन्द्वं मम दद्यान्नराधिपा शङ्के प्रसक्तो भोगेषु न शृणोषि बलं मम। तस्यैवं ब्रुवतो राजा मन्दासुर्वाक्यमब्रवीत् किं शक्यमिह कर्तुं वै कालो हि दुरतिक्रमः। न ह्यहं निर्जितो रक्षः त्वया चात्मप्रशंसिना कालेनैव विपन्नोऽहं हेतुभूतस्तु मे भवान्। किं त्विदानीं मया शक्यं कर्तुं प्राणपरीक्षये न ह्यहं विमुखो रक्षः युध्यमानस्त्वया हतः। इक्ष्वाकुपरिभावित्वात् वचो वक्ष्यामि राक्षसा यदि दत्तं यदि हुतं यदि मे सुकृतं तपः। यदि गुप्ताः प्रजाः सम्यक् तदा सत्यं वचोऽस्तु मे। उत्पत्स्यते कुले ह्यस्मिन् इक्ष्वाकूणां महात्मनां रामो दाशरथिर्नाम यस्ते प्राणान् हरिष्यति। ततो जलधरोदग्रः ताडितो देवदुन्दुभिः तस्मिन्नुदाहृते शापे पुष्पवृष्टिश्च खाच्युता। ततः स राजा राजेन्द्र गतः स्थानं त्रिविष्टपं स्वर्गते च नृपे तस्मिन् राक्षसः सोपसर्पता। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 19 सर्गः।